महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। स्थावरं जङ्गमं व्याप्तं येन कृष्णचराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। रूपेण परिज्ञातं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। सर्वश्रुतिशिरोरत्न समुपासितमूर्तये देवतामुतसूर्याय तस्मै श्री गुरवे नमः। मदर्षि जगन्नाथः मद्गुरुर्षि जगद्गुरुः देवतामुतसूर्याय तस्मै श्री गुरवे नमः। मधुरोरहितं तत्त्वं मधुरोरहितं तपः तज्ज्ञानापरं नास्ति तस्मै श्री गुरवे नमः। अन्यशाश्वतशान्तः समुपासितमूर्तये बिन्दुनान्तलपितः तस्मै श्री गुरवे नमः। ज्ञानमूलं गुरोमूर्तिः पूजामूलं गुरोपरं मन्त्रमूलं गुरोवाक्यं मोक्षमूलं गुरोकृपात्। ॐ शान्ति शान्ति शान्तिः।